सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः
सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः
सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः
सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः सत्यजीवनं सर्वप्रियं च मे देवाधिपते कामदेव नमामि त्वां मुहुर्मुहुः